दशमस्कन्धः अथ चतुष्षष्टितमोऽध्यायः 64th chapter रागं सोहिनी। श्रीशुक उवाच एकदो पवनं राजन् जग्मुर्यतु कुमारकाः विहर्तुं सामप्रद्युम्न चारुभानुगदादयः क्रीडित्वा चिरं तत्र विचिन्वन्तः विपासिताः जलं निरुदके कूपे ददृशुः सत्त्वमद्भुतम् कृकलासं गिरिनिभं वीक्ष्य विस्मितमानसाः तस्य च उद्धरणे यत्तं चकृत्ते कृपयान्विताः चर्मजैस्तान्तवैः पाशैः बद्ध्वा पीततमर्पकाः नाशक्नुवन् समुद्धर्तुं कृष्णाय चक्रुत्सुकाः तत्रागत्यारविन्दाक्षः भगवान् विश्वभावनः वीक्ष्य उज्जहार वामेन तं करेण सलीलया स उत्तमश्लोककराभिवृष्टो विहाय सद्य कृकलासरूपं संदप्त चामीकचारुवर्णः स्वर्ग्यद्भुतालङ्करणाम्बरश्रक् पप्रच्छ विद्वानपि तन्निनानं जनेषु विख्यापयितुं मुकुन्दः कस्तुं महाभागवरेण्यरूपो देवोत्तमं त्वां गणयामि नूनं दशामि वां वा कथमेन कर्मणा सम्प्रापितो अस्य ददर्ह सुभद्र आत्मानम् आख्याहि विवित्सतां नो यन्मन्यसे न क्षममत्र वक्तुम्। श्रीशुक उवाच इति स्म राजा सम्पृष्टः कृष्णेनानन्तमूर्तिना माधवं प्रणिपत्याह किरीटेनार्कवर्चसा। भृग उवाच भृगो नाम नरेन्द्रो अहम् इक्ष्वाकुतनयः प्रभो दानिष्वाख्यायमानेषु यदि ते कर्णमस्पृशन् किं नु ते अविदितं नाथ सर्वभूतात्मसाक्षिणः कालेन अव्याहतदृशो वक्ष्येतापितवाक्यया यावत्यस्ति कथा भूमेः यावत्योदिवितारकाः यावत्यो वर्षधाराश्च तावतीरददां स्मगाः पयस्विनीः तरुणी शीलरूपगुणोपपन्नाः कपिला हेम शृङ्गीः यायार्जिता रूप्यकुरासवत्सा तुकूलमालाभरणाददावहं स्वलङ्कृतेभ्यो गुणशीलवद्भ्यः सीदत्कुटुम्बेभ्यर्थव्रतेभ्यः तपश्रुत ब्रह्मवदान्यसद्भ्यः प्रादां युवभ्यो द्विजपुङ्कवेभ्यः गो भू हिरण्यायतनाश्वहस्तिनः कन्या सदा स्थिलरूप्यशय्याः वासांसि रत्नानि परिच्छदान् रतानिष्टाम् इष्टं स यज्ञैः चरितं च पूर्तं कस्यचित् द्विजमुख्यस्य पृष्टा गौर् मम गोधने सम्पृक्ता विदुषा सा च मया दत्ता द्विजातये तां नीयमानां तत्स्वामी दृष्ट्वा उवाच ममेति प्रतिग्राह्याः भृगो मे दत्तवानिति विप्रो विवदमानो मां मूचतुः स्वार्थसाधको भवान् दातापहर्तेति तच्छ्रुत्वा मे अभवद्भ्रमः अनुनीता भो विप्रो धर्मकृष्णगतेन वे गवां लक्षं प्रकृष्टानां दास्यामीशा प्रदीयता भवन्तौ अनुगृह्णीतां किङ्करस्या विजानतः समुद्धरत मां पृच्छाते पतन्तं निरये शुचौ नाहं प्रतीचे वैराजन् नियुक्त्वा स्वाम्यपाक्रमत् नान्यद्गवामपि अयुतम् इच्छामीत्यपरो व्ययो एतस्मिन्नन्तरे याम्यैः दूतैनीतोऽयमक्षयं यमेन पृष्ठतः तत्राहं देवदेवा जगत्पते पूर्वं त्वम् अशुभं पुंक्षे उताहो नृपते शुभं न अन्तं दानस्य धर्मस्य पश्ये लोकस्य भास्वदः पूर्वं देवाशुभं मुञ्ज इति प्राहपतेति सः तावद् अद्राक्षम् आत्मानं कृकलासं पतन् प्रभो ब्रह्मण्यस्य वदान्यस्य तव दास्यस्य केशव स्मृतिर्नाद्यापि विध्वस्ता भवत्सन्दर्शनार्थिनः तत्त्वं कथं मम विभो क्षिपतः परात्मा योगेश्वरैः श्रुतिदिशामलः हृद्विभाव्यः साक्षात् अधोक्षज उर्व्यसनान्तबुद्धेः स्यान्मे अनुदृश्य इह यस्य भवापवर्गः देवदेवा जगन्नाथा गोविन्दा पुरुषोत्तमा नारायणा ऋषिकेशा पुण्यश्लोकाच्युताव्यय अनुजानीहि मां कृष्णायान्तं देवगतिं प्रभो यत्र क्वापि ततश्चेतो भूयान्मे त्वत्पदास्पदं नमस्ते सर्वभावाय ब्रह्मणे अनन्तशक्तये कृष्णाय वासुदेवाय योगानापतये नमः इत्युक्त्वा तं परिक्रम्य पादौ स्पृष्ट्वा स्वमौलिनाम् अनुज्ञातु विमानाग्न्यम् आरुहते पश्यतां नृणाम् कृष्णः परिजनं प्राह भगवान् देवकीसुतः
ब्रह्मण्य देवः धर्मात्मा राजन्याननुशिक्षयन् दुर्जरं पद ब्रह्मस्वं मुक्तमग्नेर्मनागपि तेजीयसोऽपि किमुत राज्ञामीश्वरमानिना नाहं मालाहलं मन्ये विषं यस्य प्रतिक्रिया ब्रह्मस्वं हि विषं प्रोक्तं नास्य प्रतिविधिर्भुवे हिनस्ति विषमत्तारं वह्निरद्भिः प्रशाम्यति कुलं समूलं दहति ब्रह्मस्वारणिपावकः ब्रह्मस्वं दुरनुज्ञातं भुक्तं हन्ति त्रिपुरुषं प्रसख्यतु बलात् भुक्तं दशपूर्वान् दशापरान् राजानो राजलक्ष्म्यान्तान् आत्मपादं विचक्षते निरयं यो विमन्येत ब्रह्मस्वं साधु बालिशाः गृह्णन्ति यावतः पांसून् क्रन्दतां श्रुबिन्दवः विप्राणामृतवृत्तीनां धान्यानां कुटुम्बिनां राजानो राजकुल्याश्च तावतः अब्दान् निरङ्कुशाः कुम्भी पाकेषु पच्यन्ते ब्रह्मदायापहारिणः स्वदत्ता परदत्ता वा ब्रह्मवृत्तिमरेचयः षष्टिवर्षसहस्राणि विष्टायां जायते कृभिः न मे ब्रह्मधनं भूयात् यद्गृते ज्वालाल्पायुषो नराः पराजिताः चिताराज्यात् भवन्ति उद्वेजितो हयः विप्रं कृदागसमपि नैव दृह्यति मामकाः ग्रन्थं बहुशपन्दं वा नमस्कुरुत नित्यशः यदाहं प्रणमे विप्राण अनुकालं समाहितः तदा नमतयोऽयं च योऽन्यथा मे सदण्डपाक ब्राह्मणार्थो ह्यपहृतो हर्तानं पातयत्यदः अजानन्तमभिह्येनं नृगं ब्राह्मणगौरिव एवं निश्राव्य भगवान् मुकुन्दः द्वारकौकसः पावनः सर्वलोकानां विवेश निजमन्दिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे नृगोपाख्यानं नाम चतुष्षष्टितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।